व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्धनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं साम्प्रतं प्रचलति। अद्य पूर्वम् अनृष्यानन्तर्ये भिदादिभ्योऽय इति सूत्रविषये व्याख्यानं भवति। तत्रादौ काशिकाग्रन्थे एतस्य सूत्रस्य कीदृशः विचारः वर्तते तदुच्यते। अत्र एतस्मात् सूत्रात् यत् पूर्वं सूत्रं वर्तते तत्र गोत्रे कुञ्जादिभ्यश्च तस्मात् गोत्रे इत्यस्य अत्रापि अनुवृत्तिर्भवति। तेन एतस्य सूत्रस्य अर्थः भवति आनन्तर्ये अनृष्यानन्तर्ये विदादिगणपठितेभ्यः प्रातिपदिकेभ्यः गोत्रापत्ये अञ्प्रत्ययः भवति। यदात्र वैदः औरवः इति उदाहरणद्वयं पूर्वं दत्तमस्ति। विदस्य गोत्रापत्यं पुमान् वैदः, तत्र अञप्रत्ययः आदिवृद्धौ सत्याम् अन्यकार्ये कृते सति वैदः इति रूपं भवति। एवं उर्व इति शब्दः भवति। उर्वस्य गोत्रापत्यं पुमान् औरवः इति। ये पुनः अत्र अनृषि शब्दाः पुत्रादयः, ऋषि शब्दाः न भवेत्, अतएव अनृष्यानन्तरी इति लिखितमस्ति। तत्र अनृषि शब्दाः अर्थात् ऋषि विषयकाः शब्दाः न सन्ति पुत्रादयः, तेभ्यः अनन्तर इत्यस्य अनन्तरापत्ये भवति। गोत्रे तेभ्यः अनन्तरापत्ये एव भवति पौत्रः दौहित्रः। एतत् अनन्तरापत्ये विषये पुत्रस्य अपत्यं पौत्रः, दुहितुः अपत्यं दौहित्रः, अनन्तरापत्ये इति विषये। गोत्रे अनृष्यानन्तरे इत्यस्य अयम् अर्थः अनृषिभ्यः अनन्तरे भवतीति। यद् यम् अर्थं ऋष्यपत्येषु नैरन्तर्य प्रतिषेधः न कृतः स्यात् तत्र एदं न सिद्ध्यति। अर्थात ऋष्यपत्येषु नैरन्तर्य प्रतिषेधः न कृतः, नैरन्तर्य प्रतिषेध यत्र न विहितः वर्तते तत्रेदं न सिद्ध्यति। तत्र एतस्य अत्र स्थितिर्नास्ति। इन्द्रभूः सप्तमः कश्यपानाम्, अत्र यथा प्रयोगः भवति इन्द्रभूः सप्तमः काश्यपानां, कश्यपापत्यानाम् इन्द्रभूः सप्तमः। अनन्तरापत्यरूपेणैव तत्र ऋष्यणाभिधानं भविष्यति। अत्र अनन्तरापत्यरूपेणैव ऋषि अणाभिधानं भविष्यति। अर्थात ऋषि विषये अण प्रत्यय भवति, अय प्रत्ययः न भवति। अत्र स्वरे विशेषः। यः अय प्रत्ययान्तः स आद्युदात्तः, यः अण प्रत्ययान्तः सन्तोदात्तः भवति। अवश्यं चैतदेवं विज्ञेयम्। अत्र ग्रन्थकारः कथयति एतदेव विज्ञेयम्।
ऋष्यपत्ये नैरन्तर्य विषये प्रतिषेधे विज्ञायमाने कौशिकः विश्वामित्रः इति दृश्यते। तथा ऋष्यपत्ये नैरन्तर्य विषये प्रतिषेधः अत्र कृतः वर्तते अनिर्षानन्तर्ये, अर्थात् तत्र ऋष्यपत्ये नैरन्तर्य विषये अत्र प्रतिषेधः। तेन विदादिभ्यः गोत्रापत्ये अप्रत्ययः भवति। ये पुनः अत्र अनृषि शब्दः पुत्रादयः तेभ्यः अनन्तरापत्ये भवति। अनृषि शब्दः पुत्रादयः तेभ्यः अनन्तरापत्ये भवति। अन्येभ्यः विदादिगुणेभ्यः गोत्रापत्ये भवति इति तात्पर्यम्। अतएव अनिश्चानन्तर्ये इत्यस्य अर्थम् अत्र काशिकाकारः भवति अनृषिभ्यः अनन्तरे भवति इति। यदि अयम् अर्थः ऋषि अपत्येषु नैरन्तर्य प्रतिषेधः न कृत् स्यात् तत्रेदं न सिद्ध्यति। इन्द्रभूः सप्तवाः काश्यमानाम् अत्र न स्यात्, यतोहि अत्रापि तत्र अण् प्रत्ययस्य स्थाने तत्र अय प्रत्ययः स्यात्। अनन्तरापत्यरूपेण ऋषि अणाभिधानं भविष्यति, अयाभिधानं न भविष्यति इत्यस्य तात्पर्यम्। एवमेव स्वीकरणीयम् इति ग्रन्थकारः भवति। अवश्यं चेदेव विज्ञेयम् इति कथने। ऋष्यपत्ये नैरन्तर विषये प्रतिषेधे विज्ञाने कौशिका विश्वामित्रः इति अत्र अण् प्रत्ययः दुष्यति, अर्थात् अत्रापि अण् प्रत्ययः एव अनन्तरापत्य विषये भवति। गोत्रे इत्येव वैदिः, अर्थात् गोत्रा एव गोत्रापत्यं यत्र नास्ति अनन्तरापत्यं भवति तत्र अतैति सूत्रेण क्षम्यतां तत्र बाह्वादिभ्यश्च इति सूत्रेण आमां तत्र अतैति सूत्रेण इय प्रत्यय कृते सति तत्र वैदिः इति रूपं भवति। अनन्तरापत्र गोत्र विषये तु वैदः इति भवति। ननु ऋष्यणा भवितव्यम् भावादि आकृतिगणा तेन इयेव भवति। ननु च ऋषि अणा भवितव्य, अर्थात् ऋषि विषये अत्र अण् प्रत्ययः स्यात्। उच्यते भावादिगणः तत्र आकृतिगणः वर्तते, अतः तेन अत्र इय सिद्धः भवति। अर्थात् भावादिभ्यश्च इति सूत्रेण अति सूत्रेण नैत्र इति भावादिभ्यश्च अत्र आकृतिगणत्वात् एतस्य विदशब्दस्य पाठं मत्वा अत्र वैदिः रूपं भवति इति एवं रूपेण काशिकाकारः ददाति। अत्र विदादिगणे कथं भूताः शब्दाः पठिताः सन्ति एवं विषये तत्र ग्रन्थकारः वदति। विद, उर्व, कश्यप, कुशिक, भरद्वाज, उपमन्यु, किलालप, किदर्भ, विश्वानर, ऋष्टिशेण, ऋतभाग, हर्यश्व, प्रियक, आपस्तंभ, कूचवार, शरदवत, शुनक, धेनु, गोपवन, शिग्रु, बिंदु, भाजन, अश्वावतान, श्यामाक, शमाक, श्यापर्ण, हरित, किंदास, वह्यस्क, अर्कलूष, वध्योष, विष्णुवृद्ध, प्रतिबोध, रथंतर, रथीतर, गविष्ठिर, निषाद, मठर, मृद, पुनर्भू, पुत्र, दुहित्री, ननान्द्री, परस्त्री, परशुं च। अत्र एतत् वार्तिकं वर्तते अथवा गणसूत्रमस्ति परस्त्री परशुं च एवं रूपेण। एवं भूताः एते शब्दाः एतस्मिन् गणे अर्थात् विदादिगणे पठिताः सन्ति। पश्यामस्तावत् भाष्यग्रन्थम्। भाष्ये अत्र कीदृशः विचारः वर्तते तत् पश्यामः। भाष्ये तावत् अत्र सूत्रे विचारः भवति अनृष्यानन्तर्य इत्युच्यते तद्रेदं न सिद्ध्यति कौशिका विश्वामित्रः। अर्थात् अनृष्यानन्तर्य, तो अनिश्ये तत्र अनंत अनृश्य अर्थात ऋषिभिन्ने तत्र अनंतर्ये अर्थात नैतर्य विषये न भवति, नैतर्य विषये न भवति, अनैतर्य इति कथयति। तत्र कौशिकः विश्वामित्रः अत्र न सिद्ध्यति। कौशिकस्य अनन्तरा गोत्रापत्यं कौशिकः इति कथं स्यात् इति विषये अत्र चिन्तनम्। किं कारणं विश्वामित्रस्तपस्तेपे नानृषिष्यामिति। तो विश्वामित्रः अत्र तपश्चर्यां कृतवान्।
तेपे न अनऋषिः स्याम् अहम् अनऋषिः न स्याम् ऋषिः स्याम् इत्यर्थः। तस्मात् हेतुः अत्र विश्वामित्र शब्दः तपश्चर्या विषये तस्मिन् समये ऋषिः नास्ति। तत्र अनिश्चानन्तरे इत्युक्ते अत्र कौशिकः विश्वामित्र इति कथं सिद्ध्यति? तत्र भवान् ऋषिः सम्पन्नः किन्तु तपश्चर्या सह ऋषिः संजातः। स पुनस्तेपे नादृशेः पुत्रः स्याम् इति तत्र भवान् गाधिः अपि ऋषिः सम्पन्नः गाधिः इति अत्र ऋषिः भवति। स पुनस्तेपे नादृशेः पौत्रः स्याम् तत्र भवान् कुशिकः ऋषिः सम्पन्नः तदेतत् अदृश्यानन्तर्यं भवति। तद ऋषि तदेतत् ऋष्यानन्तर्यं भवति। तत्र अनृष्यानन्तर्य इति प्रतिषेधः प्राप्नोति। अतः ऋष्यानन्तर्यमेव भवति इति कृत्वा अत्र कथं कार्यं न भवति। एतद् विषये प्रदीपकारः किञ्चित् स्पष्टतया वदति। अनृष्यानन्तर्य इत्यस्य अर्थद्वयं सम्भवति। अनृष्यानन्तर्यम् अनन्तर्य इत्यस्य अर्थद्वयं सम्भवति। प्रथमार्थः कः भवति? ऋषीणाम् आनन्तर्ये अव्यवधाने न भवति। ऋषीणां यत्र आनन्तर्ये अव्यवधाने न भवति। यद्वा अनन्तमेव आनन्तर्यं तेन ऋषिभ्यः अनन्तरापत्ये प्रत्ययो न भवति। गोत्रापत्ये प्रत्ययो ऋषिभ्यः अनन्तरापत्ये प्रत्ययः न भवति। गोत्रापत्ये भवति इत्यर्थः। उभयत्रापि असमर्थ समासः। अनृष्यानन्तर्य इति विषये उभयत्र अर्थात् ऋषीणाम् आनन्तरे अव्यवधाने न भवति ऋषि इति अनृष्यानन्तर्यम् अनन्तरमेव आनन्तर्यं तेन ऋषिभ्यः अनन्तरापत्ये प्रत्ययो न भवति। उभयत्र अत्र असमर्थ समासः भवति। भवति न नयः सम्बन्धात् यतोहि अत्र नय इत्यस्य सम्बन्धः भवति क्रियया सह भवति न तु तत्र शब्देन। तत्र आद्यपक्षाश्रयेण पूर्वः पक्षः द्वितीयपक्षाश्रयेण उत्तरम्। आद्यपक्षः अर्थात् ऋषीणाम् अव्यवधाने प्रत्ययः न भवति। अत्र ऋषिभ्यः अनन्तरापत्ये प्रत्ययो न भवति। अत्र द्वितीयं समाधानं द्वितीयपक्षे समाधानं भवति। एतद्विषये नागेशभट्टस्यापि कथनम् अवलोकनीयं वर्तते। सः कथयति भाष्ये कथं तर्हि ऋषावनन्तरे नो इति कथनं वर्तते। तत्र इत्यत्र ऋषौ इति अवधेः एव अधिकरणत्वविवक्षां सप्तमी। अत्र यः भाष्यग्रन्थः वर्तते यत्र ऋषौ अनन्तरे नो ऋषौ अनन्तरे न इति अग्रे तत्र वर्तते। तत्र ऋषौ इति अवधेः तत्र अधिकरणत्वविवक्षायामत्र सप्तमी वर्तते। विश्वामित्रस्तपस्तेपि इति गाथया अन्यत्र ऋषानन्तर्या भावं सूचयति। तद् विश्वामित्र इत्यत्र न वर्तते। अनिशिपुत्राणां ऋषित्वात् यतोहि तत्र अनिशिपुत्राणामपि ऋषित्वं वर्तते। ऋषिपुत्राणामपि अनृषित्वाच्च उभयत्र स्थितिः वर्तते। एवं रूपेण विश्वामित्रविषये किम् अस्ति? विश्वामित्रः तत्र तपस्तप्त्वा स्वपितरं स्वपितामहं स्वप्रपितामहं सर्वान् ऋषित्वं तत्र आपादितवान्। तस्मात् हेतुः अतएव तत्र भाष्यकारः कथयति विश्वामित्रस्तपेन्द्रान् ऋषिस्यामिति। तत्र भवान् ऋषिः सम्पन्नः स पुनस्तपेते नानृषेः पुत्रः स्यामिति। तत्र भवान् गाधिः विश्वामित्रस्य पिता भवति। सोऽपि तत्र ऋषिः सम्पन्नः भवति। पुनस्तपसे नादृशेः पौत्रः स्याम् इति तत्र भवान् कुशिकः ऋषिः सम्पन्नः तदेतत् तत्र तदेतत्
तदेतदृश्यानन्तर्यम् तत्र तदृश्यानन्तर्यं भवति तत्र अनृश्यानन्तरि इति प्रतिषेधः प्राप्नोति तदृश्यानन्तर्यम् अत्र भवति अनृश्यानन्तर्यं नास्ति इति कृत्वा अत्र कार्यं भवितुम् अर्हति इति एतस्य तात्पर्यम् उच्यते नैष दोषः अत्र कश्चन अन्यः समादधाति नैष दोषः नैव विज्ञाते ऋष्यानन्तर्येण भवति कथं तर्हि ऋषौ अनन्तरेण इति कस्यचित् समाधानं वर्तते अत्र ऋषौ इत्यत्र यथा नागेशभट्टेन प्रतिपादितम् अत्र ऋषौ इत्यत्र अधिकरणे सप्तमी वर्तते अवधि अत्र अवधेः एव अधिकरणतपेक्षया सप्तमी भवति ऋषौ अनन्तरे यद्येवं पुनः आक्षेपः भवति यद्येवम् अनिश्यानन्तर्यवचनम् अनर्थकं संज्ञागोत्राधिकारात् अत्र निश्यानन्तरवचनं तत्र अनर्थकं कथम् अनर्थकं किं कारणं तत्र संज्ञागोत्राधिकारात् संज्ञाधिकारः गोत्राधिकारात् गोत्रविषये अत्र चिन्तनम् अस्ति अत्र अनिश्यानन्तर इति विषयस्य किमपि प्रयोजनं न वर्तते इत्यर्थः किं कारणं संज्ञागोत्राधिकारः संज्ञागोत्र इति वर्तते कः प्रसङ्गः यद् अनन्तरे स्यात् अत्र कः प्रसङ्गः यद् अनन्तरे स्यात् नैवं प्राप्नोति नार्थः प्रतिषेधः अत्र प्राप्तिरेव न प्राप्तौ सत्यां प्रतिषेधः यदा प्राप्तिरेव नास्ति तर्हि प्रतिषेधः कथम् अतः नैव प्राप्नोति नार्थः प्रतिषेधेन अथ प्रतिषेधस्य किमपि तात्पर्यं न विरुध्यते अत्येतद्विषये भाष्यकारः तत्र सामान्येन समाधाति एवं तर्हि स्थितिः स्यात् यद् अनिश्यानन्तर इति प्रतिषेधं शास्ति तज्ज्ञापयति आचार्यः वेदादिषु ये अनिर्षयः पठ्यन्ते तेषाम् अनन्तरेऽपि वृत्तिर्भवति अत्र यद्यपि अत्र प्राप्तिर्नास्ति पुनः प्रतिषेधो विहितः तेन कश्चन तत्र प्रयोजनविषयः नूतनः प्रयोजनविषयः अत्र सिद्ध्यति सः च कः वर्तते अर्थात् वेदादिषु ये एवं भूताः शब्दाः ये अनिर्षयः पठ्यन्ते तेषाम् अनन्तरे विवृत्तिर्भवति अर्थात् गोत्राप्रत्ययेऽपि प्रत्ययः भवति अनन्तरापत्तिविषयेऽपि प्रत्ययः भवति किमेतस्य ज्ञापने प्रयोजनं तत्र नानान्द्रः पौत्रः दौहित्रः इति सिद्ध्यः भवति पौत्रः अत्रापि भवति पुत्रस्य अनन्तरापत्यं पौत्रः एव गोत्रापत्यम् इति विषयेऽपि अत्र दौहित्रीत्य विषये सिद्धं भवति अत्र प्रदीपकारः किञ्चित् व्याख्याति आनन्तर्यप्रतिषेधः अनर्थकः तत्र ऋषिभ्यः गोत्रे एव प्रगोत्रे एव प्रत्ययः भवति अनऋषिभ्यस्तु अनन्तरापत्ये एव इति विषयविभागः ननु अस्मात् ज्ञापकात् अनऋषिभ्यः पत्यमात्रे प्रथमः प्रत्ययः प्राप्नोति उच्यते नैष दोषः विषयविशेषस्य अनुमानस्य आश्रयणात् अतः अत्र अनन्तरापत्ये तत्र अदृशिभ्यः अनन्तरापत्ये विपत्यमात्रे प्रत्ययः प्राप्नोति नैष दोषः विषयविवक्षा अनुमानस्य आश्रयणात् यादृशः विषयः भवति तस्य कार्यं भवति यत्र अनन्तरापत्यस्य विषयः तत्र अनन्तरापत्ये प्रत्ययः भवति यत्र गोत्राप्रत्ययस्य विषयः तत्र गोत्राप्रत्ययः भवति एवं रूपेण तस्य प्रतिपादनं कृतवान् इत्थम् अत्र अनिश्यानन्तर्ये वेदादिभ्यो इति सूत्रस्य व्याख्यानं भाष्ये अथ च तत्र एतस्य विषये अत्र समायातः अग्रे तत्र सूत्रं वर्तते वतण्डाच्च इति सूत्रं वर्तते वतण्डाच्च इति सूत्रविषये काशिकाकारः वदति आङ्गिरसे इत्येव अतः यतोहि वतण्डाच् इति सूत्रात् प्राक् यत् सूत्रं वर्तते कविबोधादाङ्गिरसे यः अत्र आङ्गिरसे अपत्यविषये गोत्रे यः प्रत्ययं शास्ति अत्र यः प्रत्ययस्यापि गोत्र तत्र गर्गादिभ्यो यः इति सूत्रात् तत्र यः प्रत्ययस्यापि अनुवृत्तिरत्र भवति तेन आङ्गिरस्य विषये वतण्डशब्दात् आङ्गिरसे अपत्यविशेषे गोत्रे यः प्रत्ययः भवति यथा वतण्डशब्दः वर्तते वतण्डस्य गोत्रापत्यं वातण्ड्यः अत्र यः प्रत्ययः वातण्ड्यः इति रूपं आङ्गिरसे इति कथं कथितं वर्तते अन्यत्र विषये तत्र अण् प्रत्ययः भवति तस्यापत्यविषये वातण्डः इति भवति वतण्डस्य गोत्रापत्यं वातण्डः आङ्गिरसः यदा भवति तदा तत्र यः प्रत्ययः किमर्थमिदं यावता गर्गादिषु अयं पठ्यते वतण्डशब्दस्य गर्गादिषु पाठः भवति तो गर्गादिभ्यः इति सूत्रेणैव यः सिद्धः
तर्हि अत्र पृथक्तया वतण्डाचिति सूत्रं कथं कृतं वर्तते इति प्रश्नः। किमर्थमिदं यावता गर्गादिषु अयं पठ्यते? उत्तरं भवति शिवादिषुपि अयं पठ्यते, तत्र आङ्गिरसे शिवाद्यणो अवादार्थं पुनर्वचनम्। यतोहि शिवादिगणेऽपि एतस्य पाठः शिवादिगणपाठः अत्र अणप्रत्ययः स्यात्, तर्हि आङ्गिरसे शिवादिगणपाठात् यः अणप्रत्ययः अत्र प्राप्तः सः न भवेत्। तदर्थम् अत्र वतण्डाचिति सूत्रं पठितं। तर्हि वतण्डाचिति सूत्रं शिवादिभ्यो अणिति प्राप्तम् अणप्रत्ययम् अवादत्वात् प्रवाद्ये अत्र यञ् प्रत्ययं विदधाति इति एतदर्थम् एतस्य पुनः कथनं वतण्डाचिति सूत्रेण यञ् प्रत्ययस्य विधानं भवति। अनाङ्गिरसेतु उभयत्र पाठसामर्थ्यात् प्रत्ययद्वयमपि भवति। अनाङ्गिरसे उभयत्र पाठः अर्थात् गर्गादिपणे पाठः तर्हि वातण्ड्यः इति, शिवादिगणे वातण्ड इति रूपद्वयं तत्र सिद्ध्यति। एवं रूपेण काशिकाकारः अत्र समाहितवान्। भाष्ये तावद् विचारः अत्र भवति वतण्डाच्च इति किमर्थमिदमुच्यते, एतत् सूत्रस्य कथनमत्र किमर्थं भवति। अत्र प्रश्नः कथं भवति, न गर्गादिभ्यो इत्येव सिद्धम्, अर्थात् गर्गादिभ्यो इति सूत्रेण एतस्य सिद्धिर्कथं न स्यात्। उच्यते लुक् स्त्रियाम् इति वक्ष्यामि, स्त्रियाम् अत्र लुक् स्यात्। यदि पुनस्तत्रैव उच्येत अर्थात् गर्गादिगणे वतण्डशब्दपाठः न तु लुक् स्त्रियाम् इति पठितव्यम् इति भावः, तत्र पाठः तथा स्यात्। तदा उच्यते नैवं शक्यम् आङ्गिरसग्रहणं हि विच्छिद्येत, एवं शक्यं नास्ति। तथा च सर्वत्र तत्र कैयटः व्याख्याति, तथा च सर्वत्र लुक् स्यात्, अत्रापि स्यात् तत्रापि स्यात्। योग विभागः अत्र अतएव कृतः वर्तते। किमर्थम् योग वतण्डाच्च लुक् स्त्रियाम् इत्येक योगः एव कथयेत्। पुनः अत्र कथनं वर्तते आङ्गिरसे तत्र शिवाद्यणबाधनार्थः अत्र योग विभागः वर्तते। वतण्ड इति शब्दसकः अर्थः उच्यते वतण्डः नाम ऋषिः, ततः ऋषित्वाद् एव अणिसिद्धे शिवादिसि अस्य यः पाठः वर्तते तो गोत्रे गर्गादिन्यायः तत्र समावेशार्थः अर्थात् गोत्र विषये गर्गादिभ्यो इति सूत्रेण न्याय स्यात्। तर्हि अनेन तु योगेन अर्थात् वतण्डाचिति सूत्रेण आङ्गिरसे अणप्रत्यये प्रत्यय प्रसंगे अत्र यः प्रत्ययः स्यात् अण न स्यात्। एतदर्थम् अत्र एतस्य पाठः अर्थात् एतस्य व्याख्यानं तथैव विहितमस्ति। यथा तत्र तादृशं व्याख्यानं काशिका ग्रन्थे समायातम् अस्ति। अग्रे तावत् एवं रूपेण एव एतस्य व्याख्यानं भाष्यग्रन्थे समायातम्। अग्रे तावत् भाष्ये यत् सूत्रं वर्तते तत् सूत्रं तदेव यस्य विषये अधुना चर्चा प्राचलत्। शिवादिभ्यो अणिति सूत्रविषये तदेव सूत्रमस्ति। शिवादिभ्यो अणिति सूत्रम् अत्र गोत्रे इत्यस्य निवृत्तिर्भवति, गोत्रे इति निवृत्तम्। अतः प्रभृति सामान्येन प्रत्ययः विज्ञायन्ते। सामान्येन यस्मिन् क्योंकि वाक्यार्थे यस्मिन् अर्थे ते भवन्ति तस्मिन् अर्थे ते भवन्तु नाम शिवादिभ्यो। अतः प्रभृति सामान्येन प्रत्ययः विज्ञायन्ते। शिवादिभ्यो अपत्ये अणप्रत्ययो यथा यथम इयादीनाम् अपवादः। शिवादिभ्यः अपत्ये अणप्रत्ययो भवति। अपत्ये नाम अनन्तरापत्ये, गोत्रापत्ये, युवापत्ये सर्वत्र तत्र भवति। यथा यथम यथा प्राप्त, यथा यथनम यथा प्राप्तम इयादीनाम् अर्थात् इ प्रत्यय प्रत्यय इत्यादीनाम् अपवादः भवति। तेन शैवः इति प्रयोगः भवति प्रोष्ठः इत्यपि। शिवस्य अपत्यं पुमान् शैवः, प्रोष्ठस्य अपत्यं पुमान् प्रौष्ठः। तक्षण शब्दोत्र पठ्यते कार्यलक्षणमुदीचाम् इयं बाधितुम्। अत्र तक्षण इति शब्दः अत्र पठ्यते। किमर्थं? कार्यलक्षणम् उदीचाम् इयं बाधितुम्। अत्र उच्यते सेनान्तलक्षणकारिभ्यश्च इत्यनेन उदीचां प्राप्तं यत्
इङ प्रत्ययः वर्तते तं बाधितुमत्र तक्षण शब्दस्य पाठः वर्तते शिवादिगणे। ण्य प्रत्ययस्य तु बाधा अत्र न इष्यते। तेन यदा अण प्रत्ययः तदा ताक्षणः इति रूपं, यदा ण्य प्रत्ययः तदा ताक्षण्यः इति रूपम् इति रूपद्वयम् अत्र सिद्ध्यति। अतः अत्र इङ प्रत्ययः न भवति, किन्तु अण प्रत्ययः शिवादिभ्यो तेन ताक्षणः इति रूपं भवति ताक्षण शब्दस्य। एवं ण्य प्रत्ययः तर्हि ताक्षण्यः इति रूपं भवति। एवं रूपद्वयमत्र साधितम्। गंगा शब्दः पठ्यते टिकादि फिञा शुभ्रादि ढका च संवेशार्थम्। अत्र गंगा शब्दस्य पाठः किमर्थं वर्तते? टिकादि शब्देभ्यः अत्र फिञ प्रत्ययः भवतु तदर्थम्। अत्र शुभ्रादि गण पठितात् अत्र ढक प्रत्ययः भवतु तस्यापि संवेशार्थं गंगा शब्दस्य पाठः। तेन गंगा शब्दस्य रूपत्रयं भवति। अर्थात् अत्र अणप्रत्ययान्तः शिवादिगण इति पाठः। अत्र तिकादि पठितात् तत्र फिञ प्रत्ययः, शुभ्रादिगण पठितात् तत्र ढक प्रत्ययः। तेन गंगायाः अपत्यं गांगः, गांगायनिः, गांगेयः इति रूपत्रयम् अस्य सिद्ध्यति। एवं विपाश शब्दः अत्र पठ्यते कुञ्जादि लक्षणे स्फाया समावेशार्थं विपाश शब्दस्य। तो विपाशस्य अपत्यं पुमान् इति विग्रहे अत्र शिवादिभ्यः अण प्रत्यय कृतस्य विपाशा इति सिद्ध्यति। एवं गोत्रादिभ्यः स्फय यत्र स्फय प्रत्यय कृते सति गोत्रादिभ्यो कुञ्जादिभ्यः स्फय अत्र स्फय प्रत्यय कृते सति अनन्तरं ण्य प्रत्यय कृते सति ञ प्रत्यय कृते सति वैशम्पायन्यः इति रूपं भवति। एवं एतद्विषये तत्र समाधानं कृतं वर्तते। अत्र शिवादिगणे कस्य शब्दस्य पाठः इति विषयेपि यत्र चिन्तनं वर्तते काशिकाग्रन्थे। काशिकाग्रन्थे स्वतन्त्ररूपेण गणपाठस्य स्थितिर्नास्ति, अपितु यत्र यत् सूत्रं व्याख्यातं वर्तते तत्रैव तस्मिन् गणसूत्रे ये यानि यानि प्रातिपदिकानि पठितानि सन्ति तेषां समेषां प्रातिपदिकानां तत्रैव उल्लेखः कृतः वर्तते। यथा अत्र शिवादिगणे शिव, प्रौष्ठ, प्रौष्ठिक, चण्ड, जम्भ, भूरि, सन्धि, मुनि, कुठार, अनभिप्लान अनभिम्लान, ककुत्स्थ, कहोड, लेख, रोध, खंजन, कोहड, पिष्ट, हेहय, खंजार, खंजाल, सुरोहिका, पर्ण, कहुष, परिल, वतंड, तृण, कर्ण, क्षीर ह्रद, जल ह्रद, परिशिक, जटिलिक, गोफिलिक, बधिरिका, मंजीरक, वृष्णिक, रेख, आलेखन, विश्रवण, रवण, वर्तनाक्ष, पिटक, पिटाक, त्रिक्षाक, नभाक, ऊर्णनाभ, जरत्कारु, उत्क्षिपा, रोहितिक, आर्यश्वेत, सुपिष्ट, खर्जूरकर्ण, मसूरकर्ण, तूर्णकर्ण, मयूरकर्ण, खडरक, तक्षण, ऋष्टिशेण, गंगा, विपाश, यस्क, लह्य, द्रुघ, अयस्थूण, भलंदन, विरूपाक्ष, भूमि, इला, सपत्नी। अत्रैव द्यचो नद्याः त्रिवेणी त्रिवेणं च इति गणसूत्रद्वयमपि पठितमस्ति। एवं अत्र शिवादिभ्यो अण् इति विषये व्याख्यानं काशिकाग्रन्थे उपलब्धं वर्तते। अत्र वयं तत्र एतस्य सूत्रविषये भाष्यग्रन्थं पश्यामः। भाष्ये कीदृशः विचारः?
किमर्थम शिवादिभ्यो अणविधीयते न यथा विहितम इत्येव उच्यते। अर्थात अण प्रत्ययस्तु तस्यापत्यम इति सूत्रेण अण प्रत्यय सर्वत्र पत्याद्यर्थे विहितः एव। तस्मादेव अत्रापि स्यात् शिवादिभ्यः अण इति पृथक्तया सूत्रं किमर्थं कृतं वर्तते इति विषये प्रश्नः अस्ति। न यथा विहितम् इत्येव उच्येत इति प्रश्नः। उच्यते शिवादिभ्यो यथा विहितम् इति यत्युच्यमाने इय प्रसज्येत। शिवादिभ्यो यथा विहितम् अगर एवं रूपेण उच्यते यत् शिवादिभ्यः तत्र अण प्रत्यय भवति, किन्तु किञ्चित् शिवशब्दः कीदृशः, तत्र अकारान्तः भवति। अतः तस्मात् एवं रूपेण ये शब्दाः अकारान्तः सन्ति तेभ्यः सर्वेभ्यः अत्र अत इति सूत्रेण इय प्रत्ययस्य। तो शिवादिभ्यो यथा विहितम् इत्युच्यमाने इय प्रसज्येते। इय अतः यथा विहितः, अतः नाम अकारान्तात् प्रातिपदिकात् विहितः वर्तते। तर्हि पुनर्वचनम् इदानीं किमर्थं स्यात्? ये तस्य बाधकाः तद्बाधनार्थम्। अत्र अण प्रत्ययस्य बाधकाः ये प्रत्ययाः सन्ति तेषाम् अण प्रत्यय बाधकानाम् इय यय प्रभृति प्रत्ययानां बाधनार्थम् एतत् शिवादिभ्यो अण इति सूत्रम् अत्र विहितमस्ति। भाष्यकारस्य मतं ते ये तस्य बाधकाः तद्बाधनार्थम् इति वर्तते। स वै नास्ति यस्तं बाधेत तत्रारम्भ सामर्थ्यात्। स वै अर्थात् सः अण प्रत्यय मुहूता नास्ति यस्तं बाधेत अर्थात ये तत्र यादि प्रत्यात्म बाधे तत्र आरंभ सामर्थ्यो विहितः न च प्राप्नोति स भविष्यति। आरंभ सामर्थ्यात् यः विहितः भवति तर्हि तत्र ये प्राप्ताः प्रत्ययाः सन्ति ते न भवन्ति न च प्राप्नोति स भविष्यति। अर्थात तत्र कश्चासो भविष्यति अणे प्रत्ययः। उत्तरार्थमेव तर्हि अर्थ उत्तरार्थमपि एतस्य स्वरूपं वर्तते। अवृद्धाभ्यो नदीमानुषेभ्यस्तन्नामिकाभ्यः अत्रापि अण् प्रत्ययस्य अनुवर्तनम् अण् इति प्रत्ययस्य अनुवर्तनम् अत्र स्यात्। एतदर्थम् अत्र एतस्य प्रयोजनं भवितुमर्हति। अत्र यथा विहितम् इति यत्युच्यमाने ढक् प्रसज्येत। ढक् अतो यथा विहितः वर्तते, अतः अत्र ढक् प्रत्ययः स्यात्। तर्हि पुनर्वचनम् इदानीं किमर्थं स्यात्? ये तस्य बाधकाः तद् प्रत्यानां ये बाधकाः सन्ति तेषामपि बाधनार्थम् एतत् सूत्रं स्यात्। पुनः उच्यते स वै नास्ति यस्तं बाधेत। एवं कश्चन नास्ति यस्य बाधनं कुर्यात्। तत्र सामर्थ्यात् यो विहितः न च प्राप्नोति स भविष्यति। अर्थात् आरम्भ सामर्थ्यात् यस्य विधानं भवति स तु भवति। तत्र अण् प्रत्ययस्य प्राप्तिर्न भवेत्, स प्रत्ययः भविष्यति यः प्राप्तः। कः पुनरसौ अणेव स्यात्, अन्यः न स्यात्। उत्तरार्थमेव तर्हि ऋष्यन्धक वृष्णुकुरुभ्यश्च अत्र अण् प्रत्ययस्य तत्र अनुवृत्तिः स्यात्। अत्र उच्यते अत्र यथा विहितम् इत्युच्यमाने इय प्रसज्येते। इय अकारान्तात् यथा विहितः भवति। पुनर्वचनम् इदानीं किमर्थं स्यात्? ये तस्य बाधकाः तदवनार्थम्। अर्थात् ये तस्य बाधकाः ये तस्य बाधनार्थम् अत्र स्यात्। स वै नास्ति यत्तं बाधेत। एवं कश्चन नास्ति यस्य बाधनं कुर्यात्। तत्र आरम्भ समयात् यो विहितः न प्राप्नोति तर्हि स भविष्यति। कश्चास्ति अणे भविष्यति। अत्र अर्थं तर्हि मातुरुत्संख्या संभद्रपूर्वायाः कन्यायाः कनीन च इति सूत्रविषयः। अर्थात् मातुसंख्या संभद्रपूर्वायाः इति सूत्रम्। अपरं सूत्रं वर्तते कन्याः कनीन च इत्यत्र प्रापणार्थम् अत्र कथम्? अत्र यथा विहितम् इत्युच्यमाने अत्र ढक् प्रत्ययः प्रसज्येत। ढक् तत्र अकारान्तात् विहितः भवति। पुनर्वचनम् इदानीं किमर्थं स्यात्? मातुः उकारं वक्ष्यामि। कन्यायाः कनीन भावम् इति मातुः उकारः भवति, कन्याः कनीन भावः भवति। एतत् प्रयोजनं स्यात्। तत्रैव अयं ब्रूयात् स्त्रीभ्यो ढक् मातुः उकारः कन्याः कनीन च। अत्र कथं कथितः वर्तते? एतस्य प्रयोजनमत्र सिद्धान्ततया भाष्यकारः समादधाति। इदं तर्हि प्रयोजनम् अयं ऋष्टिशेण शब्दः शिवादिषु पठ्यते। ऋष्टिशेण इति शब्दस्य पाठः। अत्र यथा विहितम् इत्युच्यमाने इय इति प्रत्ययस्य प्रसङ्गः स्यात्।
तम परत्वा सेनांता तत्र ण्य प्रत्ययः प्रसंगः स्यात् परत्वाद् ण्य प्रत्ययः बाधेत तत्र आरंभ सामर्थ्यात् इय प्रत्ययः स्यात् किंतु आवश्यकः कः प्रत्ययः अण् प्रत्ययः पुनः अण् ग्रहणात् अत्र अण् एव भवति अतएव अत्र एतत् सूत्रम् अत्र शिवादिभ्यो अणिति सूत्रं कृतं वर्तते। तो इत्थम् अत्र एतस्यापि सूत्रस्य व्याख्यानं सम्यक्तया भगवता भाष्यकारेण अत्र व्याख्यानं विहितम् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।